श्री लंबोदराय नमः श्री भगवतो चरणारविन्देभ्यो नमः सिद्धश्रीमन्महागणाधिपतये नमः श्री भगवतो अनन्तेश्वराभ्याय नमः लंबोदराभ्यः विनिरूपाभ्यः ब्रह्मयोगपराश्रियः गजासुताभ्यः ब्रह्मयोगपराश्रियः हे रम्भवडीश्वराभ्यः ब्रह्मयोगपराश्रियो सर्वाश्रिये जगदृष्टाभ्यः सिद्धश्रीमन्महागणाधिपतये नमः बम्बरुणाय नमः सिद्धश्रीमन्महागणाधिपतये नमः सिद्धपूर्वाभ्याय नमः श्री भगवतो चरणारविन्देभ्यो नमः नमो संभवाभ्याय नमः श्री भगवतो चरणारविन्देभ्यः ब्रह्मयोगपराश्रियो श्री भरतस्यः ब्रह्मलक्ष्मी महाप्रियः सत्रूपाभ्याय नमः यज्ञोपवीतान्ते वस्त्रधाराभ्यः ब्रह्मयोगपराश्रियो सर्वश्रिये जगदृष्टः ब्रह्मलक्ष्मी महाप्रियोऽनन्ते श्रिये धर्मरूपाभ्यः ब्रह्मलक्ष्मी महाप्रियः सर्वाभ्यः यज्ञोपवीतं परमं पवित्रं प्रजापतेन सहितं पुरस्तात् आयुष्यमग्रं प्रथमं च सोऽभ्यां यज्ञोपवीतं बलमस्तु तेजः श्री भगवच्चरणारविन्देभ्यो नमः हरि